ओम नमो भगवते वासुदेवाय। श्रीकृष्ण शरणं मम। अथ दशमस्कन्धे उत्तरार्धे षट्शीतितमोऽध्यायः। सुभद्राहरणं श्रीकृष्णस्य मिथिलागमनं। तत्र बहुलाश्वश्रुतदेवयोः सद्मनि सकृदेव प्रवेश। સુભદ્રાહરણ તથા ભગવાનનું મિથિલાપુરીમાં રાજા જનક અને શ્રુતદેવ બ્રાહ્મણના ઘરે એકી સાથે જવું. રાજોવાચ બ્રહ્મન વેદિતુમિચ્છામઃ સ્વસારં રામકૃષ્ણયોઃ યથોપયે મે વિજયો યામમાસીત પિતામહી. શ્રીશુક ઉવાચ અર્જુનસ્તીર્થયાત્રાયાં पर्यटन्नवती प्रभु गतः प्रभासमशृणोन् मातुलेयीं चात्मनः दुर्योधनाय रामस्तां दास्यतीतिह चापरे तल्पित्सु स यत्रिभूत्वा त्रिदण्डी द्वारमागमात् तत्र वै वार्षिकान् मासान् अवासित् स्वार्थसाधकः पौरैः सभाजितो भीक्ष्ण्यं रामेणा जानता च सः एकदा गृहमानीय आतिथ्येन निमन्त्रितं श्रद्धयोपहृतं भैक्ष्यं बलेन बभुजे किल. सोपश्यत्तत्र महतीं कन्या वीरमनोमहान् प्रीत्युर्फुल्ले क्षणस्तस्यां पावक्षुब्धं मनोदधे. सापि त्वं च कमे वीक्ष्य नारीणां हृदयङ्गमम् असन्ति विरीडितापाङ्गी तत्र्य हृदयक्षणा. तां परं समनुध्यायन् अनन्तरं प्रेप्सुरर्जुनः न लेभे सम्भ्रमश्चित्त कामेनातिबलीयसा. महत्यां देवयात्रायां रथस्थां दुर्गतिर्गतां जहारानुमतः पित्रोः कृष्णस्य च महारथः. रथस्थो धनुरादाय सुरांश्चारुन्धतो भटान् विद्राव्य कोशतां स्वानां स्वभागं मृगराडिव. तच्छुत्वा शुभितो रामः पर्वणीव महार्णवः गृहीतपादकृष्णेन सुहृद्भिश्चाश्वमाशाम्यत. प्राहिणोत्पारिबर्हाणि वरवध्मुर्मुदा बलः महाधनोपस्करे परथानश्वयोषितः. श्रीशुक उवाच कृष्णस्यासि द्विजश्रेष्ठ श्रुतदेव इति श्रुतः. कृष्णैकभक्त्या पूर्णार्थ शान्तकविलम्पटः. स उवाच विदेहेषु मिथिलायां गृहाक्षमी अनिहया गतारार्य निर्वर्तितनिजक्रियः. यात्रामात्रं त्वदहर्हदेवादुपनच्युत नाधिकं तावता तुष्टः क्रियाश्चक्रे यथोचिताः. तथा तद्राष्ट्रपालोऽङ्ग बहुलाश्व इति श्रुतः. मिथिलो निरहमान उभारप्ययुयज्ञौ तयो प्रसन्नो भगवान् दारुकेणाहृतं रथम् आरुह्य साकं मुनिभिर्विदेहान् प्रययौ प्रभुः. नारदो वामदेवोत्रिः कृष्णरामोऽसितोरुणिः अहं बृहस्पतिकण्वो मैत्रेयश्वश्च वानदयः. तत्र तत्र तमायान्तं पौराजानपदा नृप उपतस्थो सार्ध्यहस्ता गृहैः सूर्यमिवोदितम् आनर्कधन्वकुरुजाङ्गलकङ्कमत्स्य पाञ्चालकुन्तिमधुकेकयकोसलार्णः अन्ये च तन्मुखसरोजमुदारहास
स्निग्धे क्षणं नृपपदोष्टुभिर्नुपार्यः तेभ्यः स्ववीक्षणविनष्टतमस्त्रिदार्भ्यः क्षेमं त्रिलोकगुरुरर्थदशं च यच्छन् शृण्वन् दिगन्तधवलं स्वयशो सुभग्नं गीतं सुरैर्नुभिरगाच्छन् कैर्विदायहान् तेऽप्युतं प्राप्त्यमाकर्म्य पौराजानपदान्नृप अभियुर्मिदास्तास्मै गृहीतार्णवपाणयः दृष्ट्वा त उत्तमश्लोकं प्रीत्युफुल्लाननाशयाः कैर्धृताञ्जलिभिर्नेमुः श्रुतपूर्वास्तथा मुनीन् स्वानुग्रहाय सम्प्राप्यं मन्वानौ तं जगद्गुरुं मैथिलः श्रुतदेवश्च पादयोः पेततु प्रभो न्यमन्त्रयेतां दासारः मातिथ्येन सह द्विजैः मैथिलः श्रुतदेवश्च युगपत्सहताञ्जलि भगवांस्तदभिप्रेत्य द्वयो प्रियचिकीर्षया उभयोराविशद्गेह मुवाभ्यां तदलक्षितः श्रोतुमप्यसतां दूरान् जनकः स्वगृहागतान् आनित्येष्वासनाग्रेषु सुखासीनान् महात्मना प्रवृत्तः भक्त्या उत्कर्ष हृदयास्त्राविलेक्षणः नत्वा तदग्र्यन् प्रक्षाल्य तदपोलोपपावने सकुटुम्बो वहन्मूर्ध्ना पूजयांश्चक्र ईश्वरान् गन्धमाल्याम्बराकल्प धूपदीपार्ध्यगौरुषैः वाचा मधुरया प्रीणन् निदमाहन्नतर्पितान् पादावङ्कङ्गतो विष्णो संस्पृश्य छनकैर्मृदा राजोवाच भगवान् हि सर्वभूतानाम् आत्मसाक्षी स्वदृग्विभो अथ नस्त्यत्वपदाम्भोजं स्मरतां दर्शनं गतः स्ववचस्तद्रुतं कर्तो मस्मद्गद्गोचरो भवान् यदार्थैकान्तभक्तान्मे नानन्तः श्रीरजः प्रियः को नु तच्चरणाम्भोजमेवं विदं विसृज्य पुमान् निष्किञ्चनानां शान्तानां मुनीनां यस्त्वदात्मजं योऽवतीर्यवतिर्वंशे नृणां संवृतामिह यशोवितेन त्रच्छान्त्यैर्त्रैलोक्यवृजिनापहं नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नारायणाय वृषभे सुतास्तं तपईयुषे दिनानि कतिचिद्भूमं गृहाणो निवसद्विजैः समेत पारजरजसा पुनीदिहं निमे कुलम् इत्युपामन्त्रितो राज्ञा भगवान् लोकभावनः उवास कुर्वन् कल्याणं मिथिला नरयोषितां श्रुतदेवच्युतं प्राप्य स्वगृहान् जनको यथा नन्वा मुनिं संहृष्टो धन्वन् वासो ननर्तः तृणपीठवृद्धिश्वेता नानितेयुपवेश्य सः स्वागतेनाभिनन्द्याघ्रीन् सभार्यो वनिजे मृदा तदम्बसा महाभाग आत्मना सुगृहान्वयं स्नापयाञ्चक्र उद्धर्षो लब्धसर्वमनोरथः फलार्णशोषिरशिवामृताम्भुवि मृदा सुलभ्या तुलसी कुशाम्बुजैः आधारयामास यथोपपन्नया सपर्यया सत्त्वविवर्धनान्धसा सतर्कयामास कृतो ममान्वभूत् गृहान्धकूपे पतितस्य सङ्गमः
यः सर्वतीर्थास्पदपारणेणुभिः कृष्णेन चास्यात्मकिकेतभूसुरैः सुपविष्टान् कृतातिथ्या श्रुतदेव उपस्थितिः सभार्यस्वजनापत्य उवाचाङ्घ्रयभिर्मर्शन् श्रुतदेव उवाच नाद्य नो दर्शनं प्राप्य परं परमपुरुषः यदिर्ह शक्तिभिः सृष्ट्वा प्रविष्टो ह्यात्मसत्तया यथाशयानः पुरुषो मनसैवात्ममायया श्रुत्वा लोकं परं स्वाप्न मनोविश्यावभासते शृण्वतां गदतां शश्वत् च तां त्वाभिनवन्दतां नृणां संवदतामर्तर्हृदि भाष्यमलात्मनां हृदिस्थोऽप्यदूरस्थः कर्म विक्षिप्य चेतसाम् आत्मशक्तिभिरग्राह्यो यन्तु ते गुणात्मनां नमोऽस्तु तेऽध्यात्मविदां पराम्ने ननात्मने स्वात्मभिभक्तमृत्यवे सकारणाकारणलिङ्गमीयुषे स्वमायया संवृततद्वृरुच्चये सत्वं धादिस्वभृत्यानं किं देव कर्मामहे एतदन्तो नृणां क्लेशो यद्भवानक्षिगोचरः श्रीशुक उवाच तदुक्त्यमित्युपाकर्ण्य भगवान् तृणतार्हिता गृहीत्वा पाणिना पाणिं प्रहसंस्तमुवाचः श्रीभगवानुवाच ब्रह्मस्तेनानुग्रहार्थाय सम्प्राप्तान् विद्ययमुन्मुमें सञ्चरन्ति मया लोकान् पुरन्तपादरेणुभिः देवाः क्षेत्राणि तीर्थानि दर्शनस्पर्शनार्चनैः शनैः पुनन्ति कालेन तदप्यर्हत्तमेक्षया ब्राह्मणो जन्मना श्रेयान् सर्वेषां प्राणिनामिह तपसा विद्यया तुष्ट्या किमु मत्कलया युतः न ब्राह्मणान् मे दयितं च रूपमेतच्चतुर्भुजं सर्ववेदमयो विप्र सर्ववेदमयो हृदं दुष्प्रज्ञा अविदित्येव मवजानन्यसूयवः गुरुमां विप्रमात्मान मर्चादाविज्यदंष्टयः चराचरमिदं विश्वं भावाये चास्य हेतवः मद्रूपाणीति चेतस्या तत्ते विप्रो मदीक्षया तस्माद् ब्रह्म ऋषिनेतान् ब्रह्मन्मच्छ्रद्धयार्चव एवं चेदर्चितोऽभ्यस्ता नान्यथा भूरिभूतिभिः श्रीशुक उवाच स इत्थं प्रभुनादिष्ट सह कृष्णान् द्विजोत्तमान् आराध्येकात्मभावेन मिथिलश्चापसद्गतिम् एवं स्वभक्तयो राजन् भगवान् भक्तभक्तिमान् उषित्वाद्दिच्य सन्मार्गं पुनरुद्धारवती मगात्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रुतदेवानुग्रहो नाम षट्शीतितमोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्री गोवर्धननाथ की जय।